कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिस्सेदसादनं स्वाहा देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनोभिः यशेमदेवहितं स्वाहा स्वस्ति न इन्द्राभद्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति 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 स्वाहा ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं सत्यं वच्मि स्वाहा त्वम् अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारं स्वाहा अवधातारम् अवामूचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् स्वाहा अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्धात्तात् अवाधरात्तात् स्वाहा सर्वरोमां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि स्वाहा त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं त्वत्तिष्ठति स्वाहा सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः स्वाहा त्वं चत्वारि वा आत्मदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः स्वाहा त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु ॐ स्वाहा गणादि पूर्वोच्चार्यवर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रसितं कारेण रुद्धं स्वाहा एतत् मम मनुस्वरूपं यकारपूर्वरूपं अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं स्वाहा बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः तैषा गणेशविद्या स्वाहा गणकर्षि ऋषिर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं तदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं स्वाहा रक्तं लम्बोदरं शोधनकर्णकं रक्तभासनं रक्तगन्धानुलिप्तां रक्तपुष्पैः सुपूजितं स्वाहा भक्तानुकम्पिनं देवं जगत्कारणमच्युतं आविर्भूतं च शिष्टादो प्रकृते शावनं स्वाहा एवं ध्यायति यो नित्यं सुयोगी योगिनां वरः नमो प्रातपते नमो गणपतये नमः प्रणतपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने वर्तमूर्तये श्रीवरदमूर्तये नमो नमः स्वाहा ब्रह्मभोजाय कल्पते सर्वविघ्नैः न बाध्यते सर्वसुखमेदते स्वाहा स पञ्चमहापापा आत्ममुच्यते ताजमदीयानो दिवसकृतं पापं नाशयति प्रातरदीयामो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति स्वाहा सर्वत्रादीयानो भगविनो भवति धर्मार्थकाममोक्षे च विद्यति इच्छधर्मशीर्षमस्यायन देयं यो यदि मोहादास्यति स्वाहा समापीयान् भवति सहस्रावत्ताद्यं जपामोदीते तन्तवनेन साधयेत् अनेन गणपतिमभिषिञ्चति स्वाहा समाग्मी भवति चतुर्ध्या मनस्सञ्जमति सविद्यावान् भवति इच्छा सर्वणवाक्यं स्वाहा
ब्रह्माचारणं विद्यामपि वेद कथाति नेति यो दूर्वाङ्कुरैर्यजति तवै श्रवणोपमो भवति स्वाहा यो मोदकसहस्रेण यजति समाञ्चितफलमवाप्नोति यस्यायुज्यमध्ये प्रयुज्यति स सर्वं लभते स सर्वं लभते समाञ्चितफलमाप्नोति स्वाहा यस्यायुज्यसमिद्भिर्जयति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणानां सम्यक् ग्राहयित्वा सूर्यवर्चसी भवति स्वाहा सूर्यग्रहणे महानद्यां प्रतिमासन्निधौ वा दत्त्वा सिद्धमन्तो भवति महाविघ्नाहात्रमुच्यते महादोषात्रात्रमुच्यते स्वाहा महापापात्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति एवं वेद एवं गणपतधर्वणशीर्षोपनिषत् स्वाहा ॐ भद्रं विष्णुयामदेवाः भद्रं पश्येमाक्षभिर्विचित्राः धरेरङ्गैस्तुष्ट्वांशस्तनोभिः यशेम देवहि कञ्यदायुः स्वाहा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिष्टो वरिष्ठैः स्वस्ति नो बृहस्पतिं ददातु स्वाहा ॐ शान्ति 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 स्वाहा ఇప్పుడు ఒక ఆవర్తనం పూర్తయింది రెండవ ఆవర్తనం మళ్ళీ మొదలు పెడుతున్నాం దీంట్లో ఈ గణపతి యొక్క అధర్వణ శీర్షంలో సమస్త కోరికలు మనకు కావాల్సినటువంటిది బుద్ధి వికసించడమే కాక యోలాజైర్జయతి సయశోవాన్ భవతి యశస్సునిస్తుంది యో మోదక సహస్రేణ యజతి సహస్ర మోదకముల చేత గణపతి చేసినట్లయితే తను అనుకున్న కోరిక నెరవేరుతుందట సపాపీయాన్ భవతి సహస్రావర్తనాది ఎంతటి పాపాన్ని చేసినా కూడా దీని ద్వారా యొక్క పాపాలన్నీ కూడా నశింపజేస్తుంది అట్లాంటి యొక్క గణపతి అధర్వణ శీర్షాన్ని మళ్ళీ ఇంకొక రెండవ పర్యాయం మళ్ళీ మొదలు పెడుతున్నాం అందరూ సిద్ధంగా ఉండండి కొంచెం చిన్న పెట్టుకొని చెప్పి కొంచెం చిన్న పెట్టుకున్నది కొంచెం అవునా ఇది కాదు అది అక్కడ సమోఢమస్య భాగం సురే విష్ణు విష్ణు భద్రం కన్నే భద్రనిజామదేవాః భద్రం పశ్యేమాక్షభిర్యచత్రాः స్థిరైరంగైस्तुष्ट्वागुंसस्तनोभिः यशेम देवहि कन्यदायुः स्वाहा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु स्वाहा शान्ति शान्ति स्वाहा नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि स्वाहा त्वमेव सर्वं खलु भर्तासि त्वमेव सर्वं खलु ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि वच्मि स्वाहा अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् स्वाहा अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् स्वाहा सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि स्वाहा त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति स्वाहा सर्वं जगदिदं त्वयिरयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः पंचत्वारि ददानि स्वाहा त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः स्वाहा त्वं मूलाधारे स्थितोऽसि नित्यं
त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सु ॐ स्वाहा गणादीन् पूर्वमुज्जाद्यावनादीन् सदनन्तरम् अनुस्वारपरतरः अध्ययन् तुलसितं तारेण अर्थम् एतत्तमर्थं स्वाहा एतत्तमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्तरूपं स्वाहा तवै श्रवणोपमो भवति